नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः सांख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 70तम श्लोकः अहमत्र पठामि। आपूर्यमाणमजलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तस्मत्कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। अथ श्लोकस्य पदच्छेदः। आपूर्यमाणम् अजलप्रतिष्ठं समुद्रम् आपः प्रविशन्ति यद्वत् तद्वत् कामाः यं प्रविशन्ति सर्वे सः शान्तिम् आप्नोति न कामकामः। अथ श्लोकस्य अन्वयः। आपूर्यमाणम् अजलप्रतिष्ठं समुद्रम् आपः यद्वत् प्रविशन्ति तद्वत् सर्वे कामाः यं प्रविशन्ति सः शान्तिम् आप्नोति कामकामी न। अनन्तरं श्लोकस्य सारांशश्च। येन प्रकारेण आपूर्यमाणे अजञ्जलस्थिते च समुद्रे नानानदीभ्यः अंशांसि प्रविशन्ति तेनैव प्रकारेण यस्मिन् योगिनि सर्वाः कामाः प्रविशन्ति सः मोक्षम् अवाप्नोति। कामान् काम्यमानः मोक्षं न प्राप्नोति च। धन्यवादः।